परशिवावताराः जगद्गुरु श्रीमदाद्यशंकर भगवत्पूज्यपादाचार्याः इतः 12 शतहायनेभ्यः प्राक् भारतदेशस्य केरलेषु पूर्णानदीतटे कालट्याख्ये भूसुराग्रहारे आर्याम्बा शिवगुर्वाख्ययोः पुण्यदम्पत्योः पुत्रत्वेन अवातरन्। ते स्वस्य 8मे एव वयसि सर्वानपि वेदान् अध्यगीषत। ततः स्वमातुः आर्याम्बायाः अनुज्ञामवाप्य नर्मदानदीतटे तपस्यतः जगद्गुरु श्रीमद्गोविन्दभगवत्पूज्यपादाचार्यान् गुरुत्वेन अशिश्रियन्। तेभ्यः पारिव्राज्यं प्रणवमहावाक्योपदेशादिकञ्च अलप्सत। ततः स्वस्य 12 एव वयसि सर्वाण्यपि शास्त्राणि अध्यैषत। ततः जगद्गुरु श्रीमद्गोविन्दभगवत्पूज्यपादाचार्य